उत्तमम्. इदानीं वयम् अस्माकं नारायणीयं वर्गस्य आरम्भं कुर्मः. वयं नारायणीयस्य पठनं सरलसंस्कृतेन वयं कुर्मः. सरलसंस्कृतद्वारा नारायणीयं शृणुमः. समानमेव वयं संस्कृतद्वारा नारायणीयमपि पठामः. नारायणीयद्वारा वयं संस्कृतमपि पठामः. एवं कार्यद्वयम् अत्र भविष्यति. संस्कृतस्य श्रवणं, सरलसंस्कृतस्य श्रवणं, समानसमये नारायणीयस्य अपि अध्ययनम्. एवं कार्यद्वयं वयम् इदानीं कुर्मः. इदानीं वयं पश्यामः नारायणीयस्य विषये वयं सर्वेपि किञ्चित् जानीमः एव. पूर्वमेव वयं नारायणीयविषये श्रुतवन्तः. मेल्पत्तूर् नारायण भट्टतिरि इति एकः महापण्डितः एव नारायणीयस्य लेखनं कृतवान्, नारायणीयस्य रचनां कृतवान्. तत्र मेल्पत्तूर् नारायण भट्टतिरि कदा नारायणीयस्य रचनां कृतवान्, कस्मिन् सन्दर्भे कृतवान् इति सर्वं तस्य इतिहासः अथवा कथां वयं सर्वेपि जानीमः. गुरुवायूर् मन्दिरमस्ति केरळेषु. तत्र मेल्पत्तूर् नारायण भट्टतिरि गुरुवायूरप्पन् इति मलयाळभाषायां वदति. गुरुवायूर् पुरेशः इति नाम. गुरुवायूर् गुरुवायुपुरं तद् नाममेव अत्यन्तं दिव्यमस्ति. गुरुः इत्युक्ते आचार्यः इत्यर्थः, अथवा आध्यात्मिकक्षेत्रे अस्माकं वर्धनं कारयति सः एव गुरुः. अन्धकारात् अस्मान् प्रकाशं प्रति नयति. अन्धकार जटिलजीवने गुरुः सूर्यः इव प्रकाशं वितरति. यदा गुरोः सान्निध्ये वयं भवामः तस्मिन् सन्दर्भे स्वयमेव अन्तःकरणे विद्यमान अन्धकारः गच्छति. सः एव गुरुः. वायुः इत्युक्ते वयं जानीमः, वस्तुतया जीवः एव वायुः. प्राणाः न सन्ति चेत् वयं जीवनमेव कर्तुं न शक्नुमः. यत्र यत्र प्राणाः सन्ति तत्र तत्र जीवः अस्ति. प्राणः नास्ति इत्युक्ते जीवः अपि नास्ति. तस्मात् अस्माकम् एकैकस्य शरीरमेव पुरं. तत्र गुरुवायूर् पुरेशः इति अस्ति. गुरुः वायुः यत्र मिलति तत्र एव गुरुवायूर् इति वयं वदामः. तादृशं पुरं कुत्र? केरळे एकं स्थानमस्ति, एकं मन्दिरमस्ति, गुरुवायूर् मन्दिरमस्ति. किन्तु तादृश गुरुवायूर् मन्दिरम् एकैकस्यापि अन्तःकरणे भवितुम् अर्हता अस्ति.
अस्माकं सर्वेषाम् अन्तरङ्गे यदा गुरुः भवति, यदा वयं साक्षात् जीवनं कुर्मः, उत्तमं जीवनं कुर्मः, आध्यात्मिकजीवनं कुर्मः, आत्म अन्वेषणं कुर्मः, अहं कः इति वयं यदा अन्वेषणस्य आरम्भं कुर्मः, हू एम् ऐ इति यदा वयं चिन्तनस्य आरम्भं कुर्मः, तदा अस्माकं सर्वेषां शरीरमपि गुरुवायूर्पुरं भवति। तस्मिन् गुरुवायूर्पुरे गुरुः वायुः यत्र मिलति इत्युक्ते अस्माकं जीवनं ज्ञानं च कुत्र मिलति तदेव पुरं गुरुवायूर्पुरं। तस्य ईशः, ईशः इत्युक्ते तस्य भगवान्, यदा भगवान् गुरुवायूरप्पः भवति, यदा कृष्णः भवति, तदा अस्माकं जीवनम् आनन्ददायकं भवति। तत्र मेल्पत्तूर् तस्य जीवनघटनायामपि वदति, तस्य जन्म अत्यन्त उत्तमकुले अभवत्। सः सम्यक् ब्राह्मणकुले जन्म प्राप्य अपि बाल्यकाले आचारनिष्ठः न आसीत्, अथवा मध्यकाले यदा सः विवाहं कृतवान्, विवाह अनन्तरं सः संसारलोके व्यापृतः। गार्हस्थ्यं यदा स्वीकृतवान्, गार्हस्थ्यं सः कथं स्वीकृतवान् इत्युक्ते अच्युतः पिषारटी इति एकस्य समीपे सः अध्ययनं कर्तुं गतवान्। उत्तमरीत्या सः अध्ययनं कुर्वन् आसीत्। तस्य पुत्र्या सह एतस्य विवाह चिन्तनम् अभवत्, विवाहः करणीयः इति इच्छा जाता। अच्युतपिषारडी समीपं तेन उक्तं, ते अपि सन्तुष्टाः, कारणं मेल्पत्तूर् नारायणभट्टदिरि उन्नतकुले उत्तमकुले जातः अस्ति। तस्मात् तेन सह विवाहं कारयितुं ते अपि सन्तोषम् अनुभूतवन्तः। किन्तु विवाहानन्तरं सः संसारलोके पतितः, तस्य आध्यात्मिकचिन्तनं गतम्। भिन्नभिन्नरीत्या कथाः वदन्ति, वयं न जानीमः पूर्णतया सत्यं किम् अस्ति इति। कारणम् अस्माकं क्षेत्रे, विशिष्य संस्कृतक्षेत्रे, एवं स्वस्य हिस्टरी कोऽपि न लिखति स्म। तस्मात् वयं न जानीमः सम्यक् कथम् अस्ति इति। किन्तु भिन्नभिन्नकथाः वदन्ति। एषः यदा संसारलोके पतितः, गृहजनाः सर्वे, अथवा अच्युतपिषारडी, तस्य गृहस्य जनाः, एतस्य गृहस्य जनाः सर्वे मिलित्वा चिन्तनं कृतवन्तः, कथम् एतस्य एतादृशपतनम् अभवत्। आध्यात्मिकक्षेत्रे एतस्य उत्तमप्रवृत्तिः आसीत्, तस्य सद्बुद्धि भवतु इति तस्य ज्ञानार्थं ते एकं दैवज्ञम् आहूय, दैवज्ञः इत्युक्ते ज्योतिष्कः, तम् आहूय तत्र नारायणभट्टदिरि जीवनम् अग्रे कथं भवति, कः दोषः तस्मिन् अस्ति इति द्रष्टुं देवप्रश्नं यदा करोति, तादृशरीत्या एतस्य जीवनस्य विषये दैवज्ञचिन्तनस्य आरम्भं कृतवन्तः। तत्र 4 वा 5 दिनानि स्वीकृत्य बहवः दैवज्ञाः मिलित्वा
ज्योतिषशास्त्रस्य समग्र अवलोकनं कृत्वा बहुविध गणनां कृत्वा तत्र तत्र वयं जानीमः ज्योतिष्कस्य पुरतः एक पीठं भवति पीठे सर्वविध कार्याणि लिखित्वा संख्यां लिखित्वा तस्य हस्ते यद् कबडी भवति तद् भिन्नं भिन्नं गणनां कृत्वा भिन्न भिन्न स्थाने स्थापयति तादृशरीत्या कुत्रचित् 5 कुत्रचित् 7 कुत्रचित् 2 कुत्रचित् 1 एवं सर्वं स्थापितमासीत् ते सर्वे तत्र एव उपविशन्ति स्म तस्मिन् सन्दर्भे एषः मेल्पतूर् नारायण भट्टदिरि सः बहु विलम्बेन उत्थाय 10:00 अभवत् ब्राह्ममुहूर्ते उत्थातव्यं खलु ब्राह्ममुहूर्ते इत्युक्ते 3:00तः 6:00 पर्यन्तमेव ब्राह्ममुहूर्तं तत्र तस्मिन् समये उत्थाय स्नानं करणीयम् आध्यात्मिकजीवनस्य उत्तमकार्याणि तस्मिन् समये करणीयम् उत्तमः समयः सः सूर्योदयात् पूर्वम् अन्तिमसन्ध्या किल तुरीयसन्ध्यां समाप्य सूर्योदयात् पूर्वं घण्टात्रयपर्यन्तं भवति ब्राह्ममुहूर्तं तस्मिन् सन्दर्भे बहु उत्तमरीत्या वयं देवकार्याणि उत्तमचिन्तनसहितकार्याणि कर्तुं शक्नुमः तस्मिन् समये एव एतादृश दैवचिन्तनं सर्वं भवति किन्तु मेल्पतूर् नारायण भट्टदिरि 10:00 निद्रातः उत्थाय स्नानार्थं गन्तुम् इष्टवान् यदा सः तस्य प्रकोष्ठम् उद्घाट्य दृष्टवान् तस्य पुरतः बहवः दैवज्ञाः उपविश्य एकं किं वदामि पीठं स्थापयित्वा किमपि किमपि करोति तस्मिन् विषये तस्य बहु विश्वासः अस्ति वा नास्ति वा वयं न जानीमः सः तस्य उपरि कूर्दनं कृत्वा स्नानार्थं गन्तुम् उद्युक्तः यदा सः कूर्दनं कृतवान् तस्य वस्त्रस्य तत्र पीठे स्पर्शः अभवत् तत्र स्थापित सर्वविध गणना परिवर्तनम् अभवत् इत्युक्ते तत्र यद् वस्तु स्थापयति कबडी इति यद् वस्तु स्थापयति तत् सर्वम् इतस्ततः गतम् तदा अच्युतपिशारडी अथवा अन्य कोऽपि दैवज्ञः उक्तवान् किं कृतवान् एषः मूर्खः इति उक्तवान् तदा सः एकनिमेषाभ्यन्तरे तात् कथं तत्र कबडी सर्वं कथं तत्र आसीत् तद् सर्वं तादृशरीत्या स्थापितवान् इत्युक्ते कूर्दनसमये केवलम् एकवारं सः दृष्टवान् तत्र कथमस्ति इति तस्य स्मरणशक्ति पश्यतु सम्पूर्णं सः उत्तमरीत्या 12 अथवा 13 कतिपय स्थानेषु तद् भवति स्म तत् सर्वं 5 आसीत् तत्र 5 20 आसन् तत्र 20 30 आसन् तत्र 30 किञ्चिदपि भेदं विना सः स्थापितवान् तदा अच्युतपिशारडी उक्तवान् भगवान् कियत् केचन जनानां कृते ददाति एतादृशी स्मरणशक्ति अस्ति किन्तु किं करोति एषः कुलस्येव नाशः भवति किल एतस्य कारणेन भगवता दत्तस्य उत्तमः उपयोगः करणीयः खलु इति दुःखेन सः उक्तवान् तत् वाक्यं मेल्पतूर् अन्तः प्रविष्टम् तस्य वाक्येन सः आदिनम् उपविश्य चिन्तितवान् तस्य गुरुः अच्युतपिशारडी तस्मिन् समये रोगी आसीत् तस्य वातरोगः आसीत्
तस्मात् सः बहु वेदनाम् अनुभवति। तदापि सः ब्राह्ममुहूर्ते उत्थाय एतानि सर्वाणि कार्याणि करोति। तदपि अच्युतपिषारडि मुखतः आगतं, पश्यतु सम्यक् आरोग्यमस्ति, ऐश्वर्यमस्ति, पाण्डित्यमस्ति, धनमस्ति, सर्वविधश्रीः सर्वविध ऐश्वर्यमपि अस्ति, तदापि एषः एवम् आचरति खलु इति दुःखेन सः उक्तवान्। तत् वाक्यं गुरोः तत् वाक्यम् एतस्य अन्तरङ्गे सम्यक् आघातः कृतः। सः चिन्तितवान् एतत् उत्तमं नास्ति। सः गत्वा स्वस्य श्वशुरः तदापि तस्य समीपे सः उक्तवान्, भवान् मां शिष्यरूपेण स्वीकरोतु, अहं भवतः समीपे अध्ययनं कर्तुम् इच्छामि, मम जीवने इतः परं कथं जीवनं करणीयम् इति अहं पठितुम् इच्छामि इति सः उक्तवान्। समग्रपरिवर्तनम् आगतम् अन्तरङ्गे। वयमपि न जानीमः कस्मिन् सन्दर्भे अस्माकं किं वाक्यम् अस्माकं सम्पूर्णजीवनस्य एव दृष्टिपरिवर्तनं करोति। एकवारं दृष्टिपरिवर्तनं भवति चेत् पर्याप्तं, जीवनम् आनन्दमयं भवति। सर्वत्र आनन्दः, सुखं, पॉजिटिव इति वयं वदामः किल, भावात्मकदर्शनं करणीयं। केन कर्तुं शक्यते? स्वयमेव करणीयम्, अन्य कोऽपि मार्गः नास्ति। तदेव अत्र वदति मेल्पत्तूर्, अत्र तस्यैव विवरणं करोति। पण्डितस्य तस्य अन्तरङ्गे भक्ति उत्पन्न, उत्तमा भक्ति उत्पन्न। प्रथममेव सः किम् उक्तवान्? गुरोः रोगः कथं मया स्वीकर्तुं शक्यते? मन्त्रसिद्धिः अस्ति चेत् कर्म फलकारणेन यदा भिन्न भिन्न रोगाः भवन्ति, तान् रोगान् अन्यत्र ट्रान्स्फर् कर्तुं शक्यते। कथं ट्रान्स्फर् कर्तुं शक्यते? यः करोति तस्य तादृश बलम् आवश्यकं, तेन स्वीकरणीयं। वयमपि जानीमः बहवः वैद्याः तादृशाः सन्ति अथवा आध्यात्मिकक्षेत्रे सन्ति। ते शिष्याणां सम्यक् पालनं कृत्वा तेषां सम्यक् भवन्तु इति तेषां रोगान् स्वीकुर्वन्ति। तादृशम् अत्र गुरोः रोगं सः स्वीकर्तुम् इष्टवान्। तस्य सिद्धिम् उपयुज्य सः गुरोः रोगः तस्य भवतु इति सम्यक् प्रार्थनां कृत्वा स्वीकृतवान्। किन्तु अनन्तरमेव सः अवगतवान् तद् बहु कठिनमासीत्। वेदनया किमपि कार्यं कर्तुं न शक्यते इति अभवत्। तदा सः निश्चयं कृतवान्, इतः परं मम जीवनं भगवतः कृष्णस्य, भगवतः विष्णोः सेवां कृत्वा अहं समापयामि। यावत् कालपर्यन्तम् अस्ति तावत् कालपर्यन्तं भगवतः सेवां करोमि इति विचिन्त्य गुरुवायूर् मन्दिरं प्राप्नोति। गुरुवायूर् मन्दिरे तस्मिन् समये यः अस्माकम् आध्यात्मरामायणं लिखितवान् अथवा मलयाळभाषायां यः तत् लिखितवान्, तुञ्जत् रामानुजन् एळुत्तच्चन् इति एकः, सः अपि एतस्य समकालीनः, सः तत्र आगतवान्। तदानीं मेल्पत्तूर् नारायणभट्टदिरि तं पृष्टवान्, अहं भगवतः कथां लेखितुम् इच्छामि, किं करणीयं, कुतः आरम्भः करणीयः इति अहं न जानामि इति उक्तवान्। तदा
एഴുത്തച്ഛൻ विषये कथं भवति इत्युक्ते महापण्डितः एഴുത്തച്ഛൻ, किन्तु सर्वे तस्य परिहासं कुर्वन्ति। इत्युक्ते जातिविषये किञ्चित् चिन्तनमासीत् तस्मिन् सन्दर्भे। एഴുത്തച്ഛൻ इत्युक्ते सः ब्राह्मणः नास्ति, ततोपि किञ्चित् अधः इति किमपि चिन्तनं कुर्वन्ति जनाः। तदा एഴുത്തച്ഛൻ विषये स्वाभाविकतया वदति। एഴുത്തച്ഛൻ जनानां कार्यं किम् अस्ति इत्युक्ते नारिकेलम् अस्ति किल, नारिकेलं स्वीकृत्य शुष्कं कृत्वा नारिकेलं स्थापयित्वा तत्र एक यन्त्रं भवति, मलयाळभाषायां तस्य चक् इति वदति। तस्मिन् यन्त्रे स्थापयित्वा ततः तैलं स्वीकरोति सः। तदेव एഴുത്തച്ഛൻ किं वदामि, तस्य वर्गस्य कुलवृत्तिः। तदा एकः परिहासार्थं यदा तं दृष्टवान्, एഴുത്തച്ഛन् इति वक्तुं तं पृष्टवान् कोऽपि ब्राह्मणः अहङ्कारेण तं पृष्टवान्, एഴുത്തച്ഛन् भवतः चक् मध्ये, भवतः यन्त्रे कति नारिकेलानि भवान् एतत् कर्तुं शक्नोति इति। एഴുത്തച്ഛന്റെ चक्किल एत्र आडुम् इति मलयाळभाषायाम्। आडुः इत्युक्ते तत्र यन्त्रे तत् किं कार्यं करोति, तत् निष्पीडनं करोति ततः। तदा एഴുത്തച്ഛन् उक्तवान्, एഴുത്തച്ഛन् चक् मध्ये 6 शास्त्राणि, चतुर्वेदाः अपि आडुम् इति। 6 चत्वारि च आडुम् इति। इत्युक्ते केवलं 6 न, केवलं सामान्यतया 4 अथवा 6 एव नारिकेलं तत्र कर्तुं शक्नोति। एഴുത്തച്ഛन् उक्तवान् अत्र 6 अपि भवति, 4 अपि भवति इति। इत्युक्ते 4 वेदाः, 6 शास्त्राणि, ऋग्यजुस्साम अथर्वम् इति चतुर्वेदाः, अनन्तरं 6 शास्त्राणि अपि तत्र कर्तुं शक्यते इति। तादृशः बुद्धिमान् अस्ति एഴുത്തച്ഛन्। सः मेल्पतूर् नारायण भट्टतिरि समीपम् उक्तवान्, हास्यार्थम् उक्तवान् स्यात्। सः उक्तवान्, मत्स्यस्य स्पर्शं कृत्वा भवान् आरम्भं करोतु इति। मेल्पतूर् नारायण भट्टतिरि शुद्ध ब्राह्मणः, भट्टतिरि अस्ति, सर्वे जानन्ति। सः कथं सः मत्स्यस्य स्पर्शमेव न करोति किल सः। किन्तु अन्ये सर्वे अस्मत् सदृशजनाः तत्र आसन्, ते सर्वे किमपि चिन्तितवन्तः, एഴുത്തച്ഛन् तस्य परिहासं कृतवान् इति। किन्तु बुद्धिमान् मेल्पतूर् ज्ञातवान्, मत्स्यावतारतः आरम्भं करोतु। भागवतस्य भवान् एक किं वदामि, भागवतम् 18,000 श्लोकाः सन्ति, 18,000 श्लोकाः भागवते। तत् भवान् एक लघुरूपेण लिखतु। इत्युक्ते किञ्चित् सर्वैः पारायणं कर्तुं शक्यते, सर्वे पठितुं शक्नुवन्ति, सम्पूर्णकथायाः ज्ञानं भवति, भक्तिरसप्रधानं भवेत्। भागवतं पण्डितानां निकषो फलः इति वदति। पण्डितानां परीक्षा भागवते चलति, तावत् कठिनमस्ति भागवतं। तत् स्वीकृत्य भवान् मत्स्यं तोट् आरम्भं करोतु, मत्स्यतः भवान् आरम्भं करोतु इति उक्तवान्। मेल्पतूर् नारायण भट्टतिरि तद् ज्ञातवान्। सः गुरुवायूर्मन्दिरस्य पुरतः तत्र उपविश्य भगवतः ध्यानं कृत्वा, यस्मिन् सन्दर्भे, यस्मिन् शरीरे गुरुवायूरप्पन् जन्म प्राप्नोति तद् तस्य शरीरे अभवत्। तदेव पुरम् इति वदति। पुरम् इत्युक्ते स्थानम् इत्यर्थः, शरीरम् अस्माकं पुरम्। अस्माकं पुरे यदा गुरुः अनन्तरं वायुः, वायुः इत्युक्ते जीवः, अस्माकं जीवात्मा, गुरुः इत्युक्ते कः, परमात्मा खलु। जीवात्मा परमात्मा ऐक्यं भवितव्यम् इति कदा अस्माकम् इच्छा भवति, तदा एतत् पुरमपि गुरुवायूर् भविष्यति। नो चेत् एतत् शरीरं किं, वयं प्रयत्नेन भिन्न भिन्न पुरं कुर्मः इदानीं किल। भिन्न भिन्न भोजनम् अहं खादामि चेत् तत् भिन्न भिन्न कार्याणि शरीरे भवति। अहं मांसं खादामि इति चिन्तयतु,
मांसं खादामि चेत् एतत् शरीरं किं भवति? मांसमेव अहं प्रेषयामि चेत् शव संस्कारं कुत्र करोति किल? शवभूमिः भवति एतत्। अत्र अहं प्राणायामद्वारा अथवा नामद जपद्वारा किल अष्टाक्षरमन्त्रजपद्वारा अहम् अत्र उत्तमचिन्तनं प्रेषयामि चेत् मम शरीरमपि मम मनः अपि मम बुद्धिः अपि मम जीवात्मा अपि कुत्र वसति? गुरुवायूर्पुरे वसति। गुरुः इत्युक्ते आचार्यः, अनन्तरं वायुः इत्युक्ते अस्माकं जीवः, गुरुवायूर्पुरम् इत्युक्ते अस्माकं सर्वेषां शरीरम्, अस्माकं मनः, अस्माकं बुद्धि, एतत् सर्वं मिलित्वा जीवात्मस्वरूपे वयं किं प्राप्तवन्तः? तस्य नाम एव किम् अस्ति? गुरुपवनपुरम् इति अस्ति। अद्य आरभ्य वयं किं कुर्मः? तस्मिन् पुरे वयं संस्कृतभाषायां, सरलसंस्कृतभाषायां नारायणीयं श्रुत्वा, नारायणीयं पठित्वा, नारायणीयविषये विचिन्त्य नारायणीयस्य ध्यानं कुर्वन्तः सदा सर्वदा नारायणजपेन वयं भगवन्तं कृष्णं, भगवन्तं महाविष्णुम् अस्माकम् अन्तरङ्गे प्रतिष्ठापयामः। तदर्थम् एव वयं प्रातःकाले एतादृशकार्यस्य आरम्भं कुर्मः। अत्र अत्युत्तमरीत्या गुरुवायूर्तः एव एका बालिका अस्माकं कृते नारायणीयस्य पारायणं कृत्वा प्रेषितवती अस्ति। अहं चिन्तयामि यदा वयम् एतस्य वर्गस्य आरम्भः करणीयः इति चिन्तनं कृतवन्तः, मम पुत्री समाना अस्ति सा बालिका। सा अतिसुन्दररीत्या नारायणीयस्य पारायणं कृत्वा प्रेषितवती। निरञ्जना इति तस्याः बालिकायाः नाम अस्ति। संस्कृतभारत्याः कार्यकर्ता एव तस्याः पिता अपि तस्याः माता अपि। पिता माता अपि सदा सर्वदा संस्कृतकार्यं कृत्वा जीवनं संस्कृतक्षेत्रे ते इदानीं कार्यं कुर्वन्तः सन्ति। तयोः कृते भगवतः अनुग्रहेण गुरुवायूर्क्षेत्रे एव एषा जन्म प्राप्तवती। प्रथमं वयं तस्याः नारायणीयपारायणं श्रुत्वा एवमेव वयम् अस्माकं वर्गस्य आरम्भं कुर्मः। भवन्तः सर्वे अपि भवतां पुस्तके कथं सा पारायणं करोति इति पश्यतु। नो चेत् अग्रे अहं पाठयामि तदा श्लोकम् अपि अहं प्रदर्शयामि। प्रथमं 5 श्लोकान् एकवारं शृण्वन्तु। एकं दशकं भवति, तस्य प्रथम 5 श्लोकान् इदानीं वयं गायामः। आनन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै
निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्त्वं यत्तत् पराभ्यामपरिकलनतो निर्मलं तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्छादितपरसुखजिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्बे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कळस्त्वं सकळ इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपम् इदानीं वयं सम्यक् श्रुतिमधुररीत्या वयं नारायणीयं श्रुतवन्तः प्रथम पञ्चश्लोकान् वयं श्रुतवन्तः इदानीं तस्य अध्ययनं कुर्मः कथं तस्य पठनं करणीयं तादृशरीत्या वयम् इदानीं पठामः अत्र प्रथमपदमस्ति किं सान्द्रानन्दावबोधात्मकम् सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत् तावत् भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानां पश्यतु प्रथमपदमेव सान्द्रानन्दावबोधात्मकं पठनार्थमेव अहं पृथक् पृथक् अत्र प्रदर्शितवान् सान्द्र आनन्द अवबोधात्मकं तदेव मिलित्वा पठामः चेत् सान्द्रानन्दावबोधात्मकम् अनुपमितं काल देश अवधिभ्यां तदेव कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरु पुरुषार्थात्मकं पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत् तावत् भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम् एवमेव श्लोकस्य अध्ययने प्रथमं पदच्छेदः जातः अनन्तरं वयं पश्यामः अनन्तरं किं पदार्थः पदशः एकैकपदस्य अर्थः सान्द्र आनन्द अवबोधात्मकं परमानन्दं
तथा ज्ञानरूपं सान्द्रम् इत्युक्ते घनीभूतम् इति घनीभूतम् इत्युक्ते कः अर्थः सान्द्रं सोलिड् अभवत् सम्पूर्णम् आनन्दं जलम् इव सर्वत्र अस्ति इति चिन्तयतु तस्य रूपमेव नास्ति किल यदा जलं भवति समुद्रे जलं भवति तस्य रूपम् अस्ति वा रूपं नास्ति आनन्दमपि एवं समुद्रः इव अस्ति सम्पूर्ण आनन्दं घनीभूतम् अभवत् एकत्र घनीभूतम् इत्युक्ते किं तत्र सान्द्रता अधिकं भवति यदा दृढं भवति खररूपेण भवति तदा सर्वम् एकत्र आगच्छति घनीभूतम् अभवत् तदा रूपम् अभवत् तद् रूपमेव किं गुरुवायूर्मन्दिरे यद् विग्रहमस्ति तद् रूपं गुरुवायूरप्पन् यद् वदति तद् रूपं कथमस्ति प्रपञ्चे यद् आनन्दमस्ति सन्तोषः अस्ति उत्साहः अस्ति तद् सम्पूर्णमेकस्थाने गत्वा घनीभूतम् अभवत् तदेव सान्द्र आनन्द अवबोधात्मकं तद् कथं नेत्रद्वारा अहं द्रष्टुं शक्नोमि वा नेत्रद्वारा न अवबोधे भवति अबोधप्रबोधनम् इति एकः प्रयोगः अस्ति अबोधम् अस्माकं बोधमण्डले कीदृशकार्यं भवति ततोपि अधिकं कुत्र भवति अबोधम् अस्माकम् अबोधस्य प्रबोधनमेव उपनिषत् सर्वं तादृशम् अस्माकं ज्ञानस्य तत्र प्रवाहः भवति तत्र ज्ञानं यदा भवति तदा एव तस्य आनन्दस्य दर्शनं भवति दर्शनम् इत्युक्ते किम् अनुभवः तत्र दर्शनमिति नेत्रयोः दर्शनमिति न तस्य अनुभूतिः भवति तदेव सान्द्र आनन्द अवबोधात्मकम् अनन्तरं कथमस्ति तद् अनुपमितं सरलपदमस्ति उपमां कर्तुं न शक्नुमः तस्य अन्यत् किमपि उपमा नास्ति किल काव्ये वदति किल रामरावणयोर्युद्धं रामरावणयोरिव रामरावणयुद्धस्य उपमा कुत्र कर्तुं शक्यते रामरावणयुद्धमिव अन्यत् किमपि उपमां कर्तुं नास्ति तादृशमेव भगवतः उपमारहितः अस्ति तत्र उपमायाः अग्रे अस्ति इत्युक्ते अन्य तादृशम् अन्य वस्तु नास्ति अनन्तरं कालदेश अवधिभ्यां निर्मुक्तं कालः देशः तद् नास्ति तत्र काले न तिष्ठति देशे न तिष्ठति सीमारहितः सः मुक्तः अस्ति सीमारहितः अस्ति सीमारहितः इत्युक्ते कः अर्थः अस्माकं सर्वेषां कालः अस्ति किल इदानीं प्रातःकालः मध्याह्नकालः सायंकालः इति वयं वदामः समयः अस्ति अनन्तरं स्थानमस्ति भगवान् यत्र अस्ति सर्वत्र भगवान् अस्ति चेत् कालः देशः कथं किल इदानीं पश्यतु अहम् अमेरिकायाम् उपविश्य पाठयामि अहम् अमेरिकायां ह्यूस्टन् नगरे उपविश्य पाठयामि इदानीं कैलिफोर्निया नगरे भिन्नः कालः इदानीं न्यूयार्क मध्ये भिन्नः कालः टोरंटो मध्ये भिन्नः कालः भारते साक्षात् भिन्नः कालः इत्युक्ते अत्र दिवासमयः जायमानः अस्ति इदानीं सूर्यस्य उदयः जायमानः अस्ति तत्र तु सूर्यस्य अस्तमयं जायमानम् अस्ति वयं एक लघु भागे जीवनं कुर्मः चेत् वयम् एतत् द्रष्टुं न शक्नुमः अस्माकं कृते तस्मात् काल अतीताः न वयम् अन्यदपि एकः कालः अस्ति कः कालः वर्तमानकालः भूतं भविष्यत् पास्ट प्रेजेंट फ्यूचर यः प्रेजेंट मध्ये एव जीवनं कर्तुं शक्नोति तस्य कृते भूत भविष्यत् नास्ति वस्तुतः जीवनं तत्रैव करणीयं वयं सर्वे कुत्र जीवनं कुर्मः वयम् अधिकसमयं भूतकाले जीवनं कुर्मः तस्य दुःखं मम बाल्यकाले एवम् अभवत् यदा अहं शिशुः आसं तदा एवम् अभवत् एवं भिन्न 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 कार्याणि विचिन्त्य अहं डॉक्टर भवितुम् इष्टवान् किन्तु न अभवत्
इदानीम् एञ्जिनियर् अस्ति, तद् न पर्याप्तं तस्य। यदा एञ्जिनियर् नास्ति चेत् सः चिन्तयति, ओ अहम् एञ्जिनियर् भवितुम् इष्टवान्। एवं भूतकालान् विचिन्त्य दुःखम् अनुभवामः, अथवा भविष्यत् कालविषये आकाङ्क्षां कुर्मः। मम श्वः कथं भविष्यति, मम गृहस्य का स्थितिः, मम पुत्रस्य का स्थितिः, तस्य उद्योगः भवति वा, मम जीवनं कथं भवति, मम प्रसिद्धिः भवति वा, मम भिन्न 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 कार्याणि प्रतिक्षणम् आकाङ्क्षायाम् अथवा दुःखे जीवनं व्यापयामः। वस्तुतः कुत्र कालः एव नास्ति चेत् कुत्र जीवनं कर्तुं शक्नोति? वर्तमानकाले। वर्तमानकाले यः जीवनं करोति सः एव भगवान्। वयं सर्वे अपि वर्तमानकाले जीवनं कर्तुं शक्नुमः। इदानीम् अहं किं करोमि तस्मिन् कार्ये मम पूर्णश्रद्धा भवेत्, अन्यत् किमपि मया न चिन्तनीयम्। तदेव गीता वा नारायणीयं वा सर्वमपि पाठयति। भगवान् कीदृशः अस्ति इति वदति। भगवान् कुत्र अस्ति इति प्रथमम् उक्तं, गुरुवायूर्पुरे इति चेत् भवतः अन्तःकरणे एव भगवान् अस्ति खलु। सः भगवान् कीदृशः भवेत्? वर्तमानकाले जीवनं करोति चेत् भवान् सन्तुष्टः भवति। अनन्तरं नित्यमुक्तं, तत् कथमस्ति? शाश्वतं निरन्तरं तद् मुक्तमस्ति। मुक्तम् इत्युक्ते किं? तत्र उक्तम् इति अस्ति, तद् मुक्तम् इति करणीयं। सर्वदा मुक्तम् इत्युक्ते कः अर्थः? मुक्ति इत्युक्ते मोक्षं, स्वातन्त्र्यं, सर्वतन्त्र स्वतन्त्रः। अस्माकम् आनन्दः कदा भवति? यदा स्वातन्त्र्यम् अस्ति तदा। स्वातन्त्र्यं नास्ति चेत् वयं दुःखम् अनुभवामः, किन्तु वयं स्वयमेव बन्धनं कुर्मः अपि किल। यौवनकाले अस्माकं स्वातन्त्र्यं भवति, तदा वयं किं कुर्मः? विवाहं कुर्मः गत्वा। तावत् पर्यन्तम् एककुटुम्बेन सह एव मम सम्बन्धः आसीत् किल। मम पितुः, मम मातुः, मम सहोदरस्य, मम अनुजायाः, तत्र एकं कुटुम्बम् अस्ति। जन्मकारणेन, पूर्वजन्म आर्जित कर्म फलेन, तदपि वृथा न प्राप्तम्, अहमेव स्वयम् आनीतवान् तत्र। तेन कारणेन इदानीम् अहं न जानामि, किन्तु इदानीं ज्ञात्वा अग्रे एकं स्वीकुर्मः, विवाहं कृत्वा अन्ये एकबन्धनं कुर्मः। पत्नी, पत्न्याः गृहं, पत्न्याः अनुजाः, ज्येष्ठाः, तत्र एक बृहत् एक कुटुम्बं भिन्नं किल। एवम् एवं स्वयम् एव बन्धनं कृत्वा वयं वदामः स्वातन्त्र्यं प्रति अहं गच्छामि। ये विवाहं कृतवन्तः ते सर्वे अपि जानन्ति, विवाहानन्तरं स्वातन्त्र्यं न भवति। पुरुषः भवतु महिला भवतु, एवं भिन्नं न चिन्तयतु। अहं पुरुषः इति कारणेन महिलाविषये वदति इति नास्ति। पुरुषः भवतु महिला भवतु, विवाहं यदा करोति विवाहानन्तरं स्वातन्त्र्यं गतं, स्वातन्त्र्यं न्यूनं भवति। यदा स्वतन्त्रः नास्ति तदा दुःखम् अधिकं भवति। संसार दुःखम् इत्युक्ते तदेव। तमिळ् भाषायां पत्नी इत्यस्य नाम किं? संसारम् इत्येव। संसारम् इति वदति चेत् पत्नी इत्यर्थः तमिळ् मध्ये। तद् उत्तमं पदमस्ति संसारम् इति। मलयाळभाषायां संसारम् इत्युक्ते सम्भाषणम् अस्ति, तदपि योग्यमस्ति। तत्र यदा अस्माकं जीवने स्वातन्त्र्यं भवति तदेव नित्यमुक्तम् इति वदति तत्र किल। भगवान्, वयं भागवत भिन्न भिन्न कथा वयं पठामः खलु। भागवते अस्ति भगवान् कृष्णः एकैक गोपिकया सह भवति सः किल। तदा नारदः चिन्तितवान् एतत् कथमस्ति, एषः कथम् एतावत्यः गोपिकाभिः सह जीवनं करोति। नारदः जानाति एव अस्माकं बोधनार्थं सः तत्र प्रदर्शयति कथायाम्। एकैक
गोपिकायाः समीपं यदा गच्छति तत्र एकैककृष्णः। तथा भगवान् बहुषु सन्दर्भेषु तद् बोधितवान्। भगवान् सर्वतन्त्र स्वतन्त्रः अस्ति किल। यदा रासलीलायाः चित्रं भागवते वदति किं, गोपिका अन्तरे कृष्ण, एका गोपिका मध्ये कृष्णः। अन्यरीत्या वयं पश्यामः चेत् कृष्णः मध्ये गोपिका। कियत् सुन्दररीत्या एकवृत्तं मध्ये तिष्ठति इति चिन्तयतु। गोपिकानां मध्ये कृष्णः, कृष्णानां मध्ये गोपिका। एवमेव सा स्थितिः अस्ति। एवमेव एतद् ब्रह्माण्डमस्ति। अत्र बन्धः इत्युक्ते एतादृशबन्धः भवेत्। भगवता सह अस्माकं सम्बन्धः अस्ति चेत्, नित्यवस्तु यदस्ति तेन सह सम्बन्धः अस्ति चेत्, गोपिकाः अधिकं न पठितवत्यः चेदपि किल, गोपिकाः गोपालकानां गृहे जन्म प्राप्तवत्यः, ताः कालेज् गत्वा किमपि सर्टिफिकेट् न स्वीकृतवत्यः, डिग्री नास्ति, किन्तु गोपिकाभिः सह कथं भगवान् क्रीडति, तस्य अर्थः कः? यत्र निष्कलङ्कमनः अस्ति, कलङ्कः नास्ति, तत्र स्वयमेव तद् निर्मुक्तं नित्यमुक्तम् इति भवति। तद् मुक्तमेव सर्वदा। तस्मात् अन्तःकरणतः नित्यमुक्तिः आवश्यकी अस्ति चेत् अस्माभिः किं करणीयम्? अन्तःकरणे विद्यमान ईर्ष्या, कोपः, काम किल, एतादृश रिपूणां नाशः करणीयः। शत्रवः सन्ति तत्र, तेषाम् अस्माभिः ततः निष्कासनं करणीयम्। निष्कासनं कुर्मः चेत् वयं सन्तोषेण भवितुं शक्नुमः। पश्यतु, नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम्। एक वस्तु अवगन्तुं के मार्गाः सन्ति? एकम्, अस्माभिः तस्मिन् विषये अन्वेषणं करणीयम्। उदाहरणरूपेण अवगन्तुं शक्यते किल, ऊहं कृत्वा अवगन्तुं शक्नुमः। इदानीं प्रत्यक्षम् एक प्रमाणं, भगवान् अस्ति वा नास्ति वा इति अहं कथं जानामि? अहं दृष्टवान् इत्युक्ते कः अर्थः? मेल्पत्तूर् अथवा पून्दानम् अथवा कुरूरम्म तादृश बहवः ऋषितुल्यजनाः उक्तवन्तः गुरुवायूरप्पन् मया सह जीवनं कृतवान् इति। कथं जीवनं कृतवान्? मेल्पत्तूर् सह कथमासीत् इति पश्यतु, पून्दानेन सह कथमासीत् इति पश्यतु किल। कुरूरम्म गृहे एक सेवकः बालकः इव जीवनं कृतवान् भगवान्। तस्याः कृते किं किं कार्यम् आवश्यकं तत्सर्वं कृत्वा दत्तवान्। किन्तु विल्लुमङ्गलं स्वामियार् इति अन्य एकः अस्ति, तस्य कृते कथं जीवनं कृतवान्? अर्जुनस्य समीपं कथम् आसीत् किल, मित्ररूपेण आसीत् अर्जुनस्य समीपे। कथं वयं भावनां कुर्मः तादृशरीत्या भगवान् भवति। अस्मासु बहवः ज्ञात्वा वा अज्ञात्वा वा भगवन्तं सेवकरूपेण वयं पश्यामः। भगवान् अस्माकं सेवकः इति न पश्यतु, अहं भगवतः सेवकः। यद्यत् कार्यम् अहं करोमि तत्सर्वम् ईश्वरीयं कार्यम् इति चिन्तयति चेत् अहं भगवतः सेवकः। अहं संस्कृतकार्यं करोमि, अहं प्रातरारभ्य सायंकालपर्यन्तं संस्कृतं पाठयामि, अहम् उत्तमरीत्या प्रयत्नं कृत्वा सम्यक् अहं पाठयामि, किन्तु तस्य फलम् अहं न इच्छामि। कुत्र समर्पणं करणीयं? सर्वं भगवतः पादकमलयोः समर्पणं करोतु, तदा आनन्दः भवति। नो चेत् किं भवति? दुःखं भवति। किमर्थं दुःखं भवति? अहं कृतवान् तदापि जनाः न पश्यन्ति किल, तादृशभावः आगच्छति। अहं पाठितवान्, मम छात्राः, मम शिष्याः, अनन्तरं किमर्थम् अहं वदामि चेत् ते न शृण्वन्ति? अहं कः?
तदेव द्रष्टव्यं किल. एषः अहम् इति वदति किल, एषः अहं कः अस्ति अत्र. तस्मात् भगवान् एतदेव अस्मान् बोधयति, यत् किमपि कार्यं करोतु भवान् किल. इदानीम् एकः विद्युद्दीपस्य आविष्कारं कृतवान्. कथं सः कृतवान्? बहुवारं प्रयत्नं कृतवान्. पुनः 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 प्रयत्नं कुर्वन् आसीत्. एकस्मिन् दिने ज्वाला अभवत्, प्रकाशः जातः. समानमेव एकशिलाखण्डम् अहं भग्नं कर्तुम् इच्छामि. अहं हेमर् स्वीकृत्य शिलाखण्डस्य उपरि अहं ताडयामि. एकं वारं कृतवान्, द्विवारं कृतवान्, त्रिवारं कृतवान्, न अभवत् किमपि. 19 वारम् अहं कृतवान्, किमपि न अभवत्. किन्तु 20तम ताडने तद् भग्नम् अभवत् किल. एवं चेत् 20तम ताडनं प्रथममेव कर्तुं शक्यते वा? न. भवान् यत् कार्यं करोति भगवतः उपरि समर्पणं कृत्वा विश्वासेन करोतु, तत् कार्यं सम्भवति. तत्र कोऽपि संशयः नास्ति. बहवः भक्ताः अस्माकं पुरतः तत् प्रदर्शितवन्तः किल. भगवान् भगवतः उपासकः पून्दानं गीतमेव गीतवान्. किं? भगवन्तं सः स्वस्य शिशु इव दृष्टवान्. सः एक पङ्क्ति अस्ति तस्य ज्ञानपानमध्ये. ഉണ്ണികൃഷ്ണൻ മനസ്സിൽ കളിക്കുമ്പോൾ ഉണ്ണികൾ മറ്റു വേണമോ മക്കളായി. അദ്ഭുതകര ഘടന अस्ति तत्र. यदा पून्दानस्य पुत्रः न आसीत्, तस्य एकः पुत्रः आगतः. तस्य पुत्रस्य जन्मदिनं, प्रथम जन्मदिनसन्दर्भे तस्य गृहे जन्मदिन आघोषः चलति. तदानीं नम्बूदिरी गृहेषु एकः आचारः अस्ति. महिलाः सर्वाः यदा इदानीं मुसल्मान् महिलाः पर्दां धरन्ति किल, तादृशवस्त्रं सम्पूर्णम् आच्छादनं कृत्वा एव ताः बहिः गच्छन्ति स्म. तद् वस्त्रं तत्र गत्वा तत्र एकपार्श्वे स्थापयति, अनन्तरं गृहप्रवेशं करोति. तादृशं पून्दानस्य गृहे शिशोः जन्मदिनसन्दर्भे सर्वे बह्व्यः मातरः भगिन्यः एवम् आगच्छति स्म. सर्वाः किं कृतवत्यः? सर्वाः वस्त्रं स्वीकृत्य एकत्र स्थापयितवत्यः, अन्तः गतवत्यः. यदा नामकरणदिने इति मन्ये, अथवा जन्मदिने वा इति न जानामि, नामकरणार्थं शिशुः कुत्र अस्ति इति सर्वे अन्वेषणं यदा कृतवन्तः, शिशुः कुत्रापि नास्ति. तदानीं पून्दानस्य पत्नी सा स्मृतवती शिशुः कुत्र आसीत् इति. सा तस्याः मातृहृदये शिशोः जीवः भवति किल. सा चिन्तितवती. तत् प्रकोष्ठं गत्वा सा दृष्टवती, वस्त्राणां यः पर्वतः अस्ति तत्र अधः शिशुः आसीत्. शिशुः मरणं प्राप्तवान्. तदा तस्य मनसि अस्माकं चेत् वयं सर्वे किं कुर्मः? ओ गुरुवायूरप्प, भवतः शापं कुर्मः किल. भवान् अस्मिन् दिने एव किमर्थं कृतवान्? मम गृहे कथम् एतादृशकार्यम् आगतं? किमर्थं भवान् कृतवान् इति वयं रोदनं कुर्मः तत्र. किन्तु सः रोदनं न कृतवान्. सः स्वस्य अन्तरङ्गे सः भगवन्तं कृष्णं पुत्ररूपेण अथवा पौत्ररूपेण, पुत्रस्य पुत्ररूपेण सः लालनं कर्तुम् आरब्धवान्. तस्मिन् दिने तादृशं भवेत्. अस्माकं जीवने एका घटना यदा आगच्छति, तां घटनां स्वीकृत्य आध्यात्मिकमार्गे वयं प्रयाणं कर्तुं शक्नुमः चेत्, यदा मेल्पत्तूर् इव, पून्दानम् इव, अथवा कुरूरम्मा इव, मञ्जुला इव वयं भगवन्तं द्रष्टुं शक्नुमः, साक्षात् अनुभोक्तुं शक्नुमः. तादृश भगवान् कीदृशः अस्ति इति वदति.
നിഗമശതസഹസ്രേണ നിർഭാസ്യമാനഃ സഹ. നിഗമ ഇത്യുക്തെ വേദഃ. സഹസ്ര വേദാനാം കാരണേന വേദൈഃ തസ്യ महिमा उद्घोषिता अस्ति. तादृशः अस्ति भगवान्, तावदस्ति भगवती. दृष्टमात्रे पुनः एवं सर्वम् अस्ति चेदपि विभिन्नप्रकारेण स्पष्टः भवति. कथं कथं स्पष्टः भवति? कदाचित् पुत्ररूपेण भवति, कदाचित् पितृरूपेण भवति, कदाचित् मित्ररूपेण भवति. एकैकस्य एकैकरूपेण सः स्पष्टः भवति. किन्तु तस्य एक स्वभावः अस्ति, सः अस्पष्टः अपि भवति. एकनिमेषं भवान् पश्यति, अग्रिमनिमेषे भवान् न पश्यति. तदेव दृष्टमात्रे पुनः अस्पष्टः. अनन्तरम् ഒരു പുരുഷാർത്ഥാത്മകം ശ്രേഷ്ഠപുരുഷാർത്ഥം തസ്യ പ്രദാതാരം ശ്രേഷ്ഠം പുരുഷാർത്ഥം സർവം ദദാതി. കിം പുരുഷാർത്ഥം? ധർമ്മ അർത്ഥ കാമ മോക്ഷ. ക്രമശഃ മോക്ഷപര്യന്തം സഹ ദദാതി ഇത്യർത്ഥ. ശ്രേഷ്ഠപുരുഷാർത്ഥ മോക്ഷ, മോക്ഷപര്യന്തം സഹ ദദാതി. കാരണം കിം? ബ്രഹ്മതത്വം. സഹ ഏവ ബ്രഹ്മതത്വം അസ്തി. സഹ ഏവ ഭവതഃ അന്തരംഗേ വിദ്യമാന തത്വം. തത് തത്വം പ്രകാശയതി. തത് ത്വം അസി ഇതി വയം അവഗച്ഛാമः. തത്വമസി ഇതി വയം അവഗന്തും ശക്നുമः. തത് താവത് ഗുരുപവനപുരേ. തത് ക്രമേണ ഗുരുപവനപുരേ യത്ര ഗുരുഃ വായുഃ സമ്മിളതി തത്ര ഭാതി സാക്ഷാത്. തത്ര കിം ഭവതി? സാക്ഷാത് ദൃശ്യത്തെ. ഹന്ത ഭാഗ്യം ജനാനാം. കേഷാം ഭാഗ്യം? ജനാനാം ഭാഗ്യം. യേ തത്ര തസ്മിൻ കാര്യേ പ്രവൃത്താഃ ഭവന്തി തേഷാം ജനാനാം കീദൃശം ഭാഗ്യം ഇതി തത്ര ഉക്ത്വാ അസ്യ ശ്ലോകസ്യ പദസ്യ പ്രത്യേകം പദസ്യ അർത്ഥഃ അസ്മാഭിः ഉക്തः. സാമാന്യ അർത്ഥः अपि एकवारम् उक्त्वा अहम् एतद् अद्यतनवर्गं वयम् अत्र समापयामः. श्लोकः अस्ति सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम्. सामान्य अर्थः अस्ति गुरुपवनपुरे विद्यमानः देवः परमानन्दस्वरूपः ज्ञानरूपः च सः घनीभूतः आनन्दः. गुरुवायूर्मन्दिरे यद् विग्रहमस्ति तद् विग्रहम् इति चिन्तयतु. अथवा अस्माकम् अन्तरङ्गे यः गुरुवायूर्पुरेशः अस्ति सः आनन्दं घनीभूतः इव अस्ति. अनन्तरं सः कीदृशः अस्ति? उपमातीतः अस्ति. अयं देवः कालदेश इत्यादि सीमारहितः अस्ति, नाशरहितः अस्ति. निरन्तरं विद्यमानः अयं देवः अनेकैः वेदैः प्रमाणीकृतः अस्ति. वेदे एतस्य उक्तिः अस्ति. विभिन्नप्रकारेण अस्य निरूपणे कृते सत्यपि अयम् अस्पष्टः अस्ति. सर्वरीत्यापि स्पष्टं कृतं चेदपि सः अस्पष्टः अपि अस्ति. धर्मार्थकाममोक्षेषु श्रेष्ठः परमार्थस्य मोक्षस्य प्रदाता दानं सः करोति. तं ब्रह्मस्वरूपं गुरुवायुपुरे साक्षात् दृश्यते. तम् अस्माकं सर्वेषाम् अन्तरङ्गे नारायणीयस्य अध्ययनेन, नारायणीयस्य पारायणेन, नारायणीयस्य श्रवणेन, नारायणीयस्य अर्थचिन्तनेन, नारायणीयं यदा वयम् आस्वादयामः तदा
अस्माकम् अन्तरङ्गे तादृशं गुरुभवनपुरेशं वयं द्रष्टुं शक्नुमः चेत् अहो भाग्यम् अहो जनानां भाग्यमेव एतत् इति उक्त्वा अद्यतनवर्गं वयम् अत्र उपसंहरामः। सर्वेषां नमस्कारः। अत्र अस्माकं यूट्यूब् चैनल मध्ये एतत् भविष्यति, तस्मात् पुनः पुनः भवन्तः द्रष्टुं शक्नुवन्ति। तत्र श्लोकमपि भवन्तः पश्यन्तु, अर्थमपि पश्यन्तु, पदार्थमपि पश्यन्तु। अन्वयक्रमेण पदार्थः तत्र लिखितः अस्ति, तस्मात् अन्वयः पृथक् न लिखितः, तदपि भवन्तः अवगन्तुं शक्नुवन्ति। पुनः पुनः भगिन्याः निरञ्जनायाः तद् श्लोकं श्रुत्वा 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 वयं सर्वेपि एकसप्ताहाभ्यन्तरे एतं श्लोकम् अस्माकम् अन्तरङ्गे प्रतिष्ठापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवाद महोदय, पुनर्मिलामः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवाद। नमस्कार।